ॐ प्रातरग्निं प्रातरिन्द्रगुं हवामहे प्रातर्मित्रावरुण प्रातरश्विनाः प्रातर्भगं भूषणं ब्रह्मणस्पतिं प्रातः सोममुत रुद्रगुं हुवेम प्रातर्जितं भगमुग्रगुं हुवेम वयं पुत्रमधीतेर्यो विधर्ता आध्रश्चिद्यं मन्यमानस्थुरश्चिद्राजा छिद्यं भगं भक्षीद्याः भगप्रणेतर्भगसत्य राधो भगेमां धियमुद वदधन्नः भगप्रणो जनय गोभिरश्वैर्भगप्रणृभिर्नृवन्तस्याम उदेधानीं भगवन्तस्यामोत प्रभित्व उदमध्ये अह्नाम् उदोदिधा मघवन् सूर्यस्य वयं देवानागुं सुमतौ स्याम भग एव भगभागुम् अस्तु देवास्तेन वयं भगवन्तस्याम त्वं त्वा भग सर्व इज्जो हवि मिसानो भगपुर येथा भवेह समध्वरा योषसो न मन्त तदिक्रावेव शुचये पधाय अर्वाचीनं वसुविधं भगन्नो रथ विवाश्वावाजिन आवहन्तु अश्वावतीर्गोमतीर्न उषासो वीरवती सतमुच्छन्तु भद्राः घृतं दुहाना विश्वदप्रभीना यूयं पात स्वस्तिभिः सदा नः। यो माग्ने भागिनगुं सन्तमथा भागं चिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु। ॐ शान्ति शान्ति शान्तिः। ॐ।